ॐ नमो वेङ्कटेशय श्रीवेङ्कटेश्वर पञ्चकस्तोत्रं श्रीधराधिनायकं श्री श्री श्रीतापवर्कदायकं श्रीगिरीशमित्रमम्बुजे क्षणं विचक्षणं श्रीनिवासमादिदेवमक्षरं परात्परं नागराड्गिरीश्वरं नमामि वेङ्कटेश्वरम् उपेन्द्रमिन्दुशेखरारविन्दजामरेन्द्र बृन्दरकादिसेव्यमानपादपङ्कजद्वयं चन्द्रसूर्यलोचनं महेन्द्रनीलसन्निभं नागराड्गिरीश्वरम् नमामि वेङ्कटेश्वरं नन्दगोपनन्दनं सनन्दनाधिवन्दितं कुन्दकुट्मलाग्रदन्तमिन्दिरामनोहरं नन्दकारबिन्दशङ्खचक्रशार्कसाधनं नागराड्गिरीश्वरं नमामि वेङ्कटेश्वरं नागराजपालनं भोगिनाथसायिनं नागवैरिगामिनं नगारीशत्रुसूदनं नागभूषणार्चितं सुदर्शनात्युदायुधम् नागराड्गिरीश्वरं नमामि ना वेङ्कटेश्वरं तार हीरशारदाभ्रतारकेशकीर्ति संविहारहारमादिमद्यान्तशून्यमौव्ययं నాగరా గిరీశ్వరం నమామి వెంకటేశ్వరం ఇది శ్రీ వెంకటేశ్వర పంచక స్తోత్రం సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి